अद्य वयं लघुसिद्धान्तकौमुद्याः पूर्वकृदन्तप्रकरणं पठामः। अद्य वयं चतुर्थभागे सूत्राणि पठामः। प्रथमं सूत्रमस्ति यत्र विड्वनोरनुनासिकस्यात्। विड्वनोः अनुनासिकस्य आत्। एतस्य सूत्रस्य पदच्छेदः यदि क्रियते तर्हि विड्वनोः एकं पदम्, अनुनासिकस्य इति द्वितीयं पदम्, आत् इति तृतीयं पदम्। एतत् सूत्रम् अष्टाध्याय्याः षष्ठ अध्यायस्य चतुर्थपादस्य 141तमं सूत्रमस्ति। अनुनासिकस्य आत्वं करोति, आत्वविधानं करोति, अतः अनुनासिकस्य आ भवति, आत् भवति, विट् अथवा वन प्रत्यय परे भवति तदा। विजायते इति विजावा। उदाहरणानि पश्यामः। विजायते इति विजावा। ओण्ड्रि अपनयने धातु ओणति अपनयति पापादिकं हरति इति अवावा ब्राह्मणी। अवावा। विचति रोषति इति रोट। रुषति रोषति इति रोट, रेषति इति रेट। रुष ऋष इति धातुद्वयमपि हिंसार्थे अस्ति। सुष्ठु गणयति इति सुगण। एवं एतस्य सूत्रस्य उदाहरणानि सन्ति। अवावा, विजावा। रूपाणि साधयामः। विजावा इत्यत्र विजायते इति विग्रहे वि उपसर्गपूर्वकात् वन धातोः अन्येभ्योऽपि दृश्यन्ते इति सूत्रेण वनि प्रत्यये अनुबन्धलोपे वि जन् वन इति जाते विड्वनोः अनुनासिकस्यात् इति सूत्रेण वन प्रत्यय परे अस्ति। अतः अनुनासिक जन धातुस्थ नकारः अनुनासिकः अस्ति। तस्य आत्वे वि जय आवन अकः सवर्णे दीर्घे इति दीर्घे विजावन इति जाते कृतदि समासाश्च इति सूत्रेण प्रातिपदिक संज्ञायां स्वौजस् मौट् इत्यादिना सूत्रेण प्रथमैकवचने सुप्रत्यये अनुबन्धलोपे विजावन स इति जाते। सुट् नपुंसकस्य इति सूत्रेण सुट् ए नपुंसकस्य। तो सुट् मध्ये आगच्छति, स प्रथमा एकवचने सु आगच्छति। सु औजस् अम् औट् एतानि पञ्चस्थानानि सर्वनाम संज्ञानि भवन्ति एतेन सूत्रेण। तस्य लाभः है सर्वनाम स्थाने चासंबुद्धौ इति सूत्रेण उपधा दीर्घे विजावान स इति जाते हलंग याभ्यो दीर्घात् सुतिस्य पृक्तम हल इति सैलोपे नैलोपः प्रातिपदिकान्तस्य इति नैलोपे विजावा इति रूपम सिद्धम। द्वितीयम् उदाहरणमस्ति यस्य अवावा। ओणति अपनयति पापादिकं वा हरति इति विग्रहे ओण्ड्रि धातोः अन्येभ्योऽपि दृश्यन्ते इति सूत्रेण वनि प्रत्यये अनुबन्धलोपे ओण वन इति जाते
आर्धतुकत्वात् आर्धतुक षड्वलादे इति वलादि आर्धतुके प्राप्ते इडागमे प्राप्ते नेड वशीकृति इति निषेधे। विड्वनोरनुनासिक स्यात् इति सूत्रेण णकारस्य नकारे अनुनासिके अस्ति तस्य आत्वे ओ आ वन इति जाते एचो यवायावः इति सूत्रेण ओकारस्य अवादेशे अव आ वन इति जाते अवावन इत्यस्य कृतदि समासाश्चेति सूत्रेण कृदन्तत्वात् प्रातिपदिक संज्ञायां स्वौजस् मौट इत्यादिना सूत्रेण प्रथमाया एकवचने सुयुक्तौ सर्वनाम संज्ञायां सर्वनाम स्थाने च असंबुद्धौ इति नान्त रोषति हिनस्ति इति विग्रहे हिंसकः इति अर्थे रुष धातोः अन्येभ्योऽपि दृश्यन्ते इति विच प्रत्यये अनुबंधलोपे विच इत्यस्य विट इति रूपं भवति प्रथमायां विट विड विचौ विचः एवं रुष व इति जाते अप्रिक्त एकाल प्रत्यय इति अप्रक्त संज्ञायां वेर प्रत्यस्येति वैलोपे रुष इति जाते प्रत्ययलोपे प्रत्ययलक्षणम इति नियमानुसारम प्रत्यय लुप्ते अपि यदा प्रत्ययस्य लोपः संजायते तदापि प्रत्ययलक्षण कार्यं भवति एव प्रत्यय निमित्तं यत् अंग कार्यं भवितव्यं तद् भवति एव अतः अत्र पुगन्त लघुपदस्य च द्वारा उपधा दीर्घे रोष इति जाते रोष इत्यस्य कृदन्तत्वात् प्रातिपदिक संज्ञायां कृतदि समासाश्चेति सूत्रेण स्वौजस् इत्यादिना सूत्रेण प्रथमैकवचने सुप्रत्यये अनुबंधलोपे रोष स इति जाते हलंग्यादि लोपे हलंग्याभ्यो दीर्घात् इति जलाम जशवन्ते इति सूत्रेण सस्यडत्वे रोड इति जाते वावसाने इति सूत्रेण विकल्पेन दस्य तत्वे अर्थात चर्त्वे रोट इति रूपम पक्षे विकल्पा भावे रेट रेड यह हिंसके भवति स रोट रोड अपि भवति रेट रेड अपि भवति रुष ऋष इति धातु द्वयमपि हिंसार्थकम् रेशति हिनस्ति इति विग्रहे हिंसकः इति अर्थे ऋष धातोः पूर्ववत् अन्येभ्योऽपि दृश्यन्ते इति विच प्रत्यये विचः सर्वापहारी लोपे सर्वापहार लोपे वकारः अपि गच्छति पूर्णरूपेण विच गच्छति ऋष इति शेषे भवति अत्र पूर्ववत् प्रत्ययलोपे प्रत्ययलक्षणम् इति नियमानुसारं पुगन्त लघुपदस्य च द्वारा उपधा गुणे उपधा अस्ति इकारः ऋष इत्यत्र इकार अलोन्त्यात् पूर्व उपधा तो इकारस्य एकारे गुणे रेश इति जाते कृतदि समासाश्चेति प्रातिपदिक संज्ञायां स्वौजस् मौट इत्यादिना सूत्रेण प्रथमायाः एकवचने सुप्रत्यये अनुबंधलोपे रेश स इति जाते हलंग्याभ्यो दीर्घात् सुतिस्ति पृक्तम हल इति सूत्रेण विकल्पेन अवसाने डस्य टत्वे अर्थात चर्त्वे रेट इति रूपम पक्षे सुगण इति रूपम सिद्धं भवति। अग्रे उदाहरणं सूत्रं वर्तते क्विप च विद्यार्थिनः अस्मिन् सूत्रे पदद्वयम् एकं क्विप
प्रथमान्तं पदं, च इति अव्ययपदमस्ति। तृतीयाध्यायस्य द्वितीयपादस्य 67तमं सूत्रमस्ति। 67तमं विधानं क्विप विधानं करोति, अतः विधिसूत्रम्। अन्येभ्योऽपि दृश्यन्ते इति सूत्रेण यथा क्वनि आदय प्रत्ययाः इति विधानं भवेत्। एतदर्थमेव कथ्यते अयमपि दृश्यते। अस्य अर्थः अस्ति अयमपि दृश्यते। नीचे पूर्णार्थ है, स्पष्टार्थ है, लिखित है सोपपदेभ्य निरुपपदेभ्य वा। उपपदम पूर्वं भवेत् अथवा उपपदम न भवेत् तदा सर्वधातुभ्यः छन्दसि लोके च। छन्दसि इत्युक्ते वेदे, लोके च लौकिक संस्कृते, वैदिक संस्कृते च क्विप प्रत्ययः स्यात् इति सूत्रार्थः। उदाहरणम् उखासरत्, पर्णध्वत्, वाहभ्रट् इति त्रीणि उदाहरणानि क्विप प्रत्ययस्य एतस्य सूत्रस्य सन्ति। उखायाः स्रंसते, उखा एकं पात्रं भवति, पतेली डेक्ची किमपि वदन्ति। उखाया स्रंसते किमपि निर्गच्छति तत् भवति उखास्रत्। उखायाः इति उपपद पूर्वका स्रंसु अवस्रंसने धातुः क्विप च इति सूत्रेण क्विप प्रत्यये क्विपः सर्वापहारलोपे। सर्वापहारलोपे इत्यस्य तात्पर्यमस्ति क्विप इति पकारस्य अलन्त्यं द्वारा संज्ञा, ककारस्य लसक्व तदिते द्वारा संज्ञा, इकारस्य उपदेशजनासिक द्वारा संज्ञा, त्रयाणामपि संज्ञकानां तस्य लोपः द्वारा लोपः। अवशिष्टस्य वकारस्य अप्रिक्त संज्ञा, अप्रिक्त एकाल प्रत्ययः इति सूत्रेण वेर प्रत्ययस्य द्वारा वकारस्य लोपः। इत्युक्ते एतेषां सर्वेषामपि लोपः भवति, तस्य नाम अस्ति सर्वापहार लोपे। संक्षेपेण उखास ङसि स्रस इति जाते। अत्र क्विप प्रत्ययः कित् अस्ति, अस्मात् कारणात् अनिदितां हल उपधाया किङ्क्ति इति सूत्रेण उपधा लोपे उखांग अस स्रस इति जाते। उपपद मतिंग इति सूत्रेण उपसमासे समासत्वात् कृतदि समासाश्चेति प्रातिपदिक संज्ञायां सुपो धातु प्रातिपदिकयोः इति सुब्लुकी। उखा स्रस इति जाते कृतदि समासाश्चेत्यस् इत्यनेन पुनः प्रातिपदिक संज्ञायां सु आगच्छति। सु प्रथमाया एकवचने अनुबंध लोपे उखास्रस से इति जाते। हलंग्याभ्यो दीर्घात् सुतिस्य प्रिक्तम हल इति सूत्रेण से लोपे उखास्रस इति जाते। वसु स्रंसु ध्वंस्वन डुहाम दयति सूत्रेण पदांत सस्य दत्वे उखास्रद इति जाते। वावसाने इति सूत्रेण दकारस्य तकारे चत्वे विकल्पेन उखास्रद, विकल्पाभावे उखास्रद। प्रिय विद्यार्थिनः, यथा उखास्रद अस्ति तथैव पर्णध्वत अपि सिद्ध्यति। पर्णात् ध्वंसते पृथक् भवति, पर्णात् पृथक् भवति इति पर्णध्वत भवति इति विग्रहे। पर्णात् इति उपपद पूर्वकात् ध्वंसु अवस्रंसने धातोः स्रंसु ध्वंसु अवस्रंसने पृथक् भवने अर्थे क्विप चेति क्विप प्रत्यये क्विपः सर्वापहारी लोपे पूर्ववत् पर्ण अस ध्वंस इति जाते। कित्वात् अनिदितां हलोपदाय किंक्ति इति सूत्रेण उपधा लोपे पर्ण अस ध्वस इति जाते। उपपद मतिंग इति उपसमासे कृतदि समासाश्चेति प्रातिपदिक संज्ञा सुपो धातु प्रातिपदिकयो इति ङसि इति असित्यस्य सुपः लुकी। पर्णध्वस इति जाते। पर्णध्वस इत्यस्य कृतदि समासाश्चेति सूत्रेण समासत्वात् प्रातिपदिक संज्ञायां सौजस। पर्णध्वत इति रूपद्वयं सिद्धं भवति। तृतीयम् उदाहरणमस्ति वाहभ्रट्। वाहात् भ्रंशते भ्रश्यति वा।
अश्वात यह कोपि पतति सह भवति वाह भ्रट। इति विग्रहे वाहात ङसि अस्ति अत्र इति उपपदात् भ्रंशु अवसरंसने धातोः अधः पतने वा धातोः अवसरंसनम अथवा अधः पतनम इति अर्थद्वयमस्ति भ्रंशु धातोः। क्विप्चेति क्विप्रत्यय क्विपः सर्वापहारि लोपे पूर्ववत् वाह ङसि भ्रंश इति जाते अनिदिताम हलुब्दाय किंक्ति इति सूत्रेण उपधाभूतस्य नकारस्य लोपे। तो वाह अस भ्रश उपपद समासे प्रातिपदिक संज्ञा सुपो धातु द्वारा सुब्लुकी वाह भ्रश इति जाते। पुनः एकदेश न्यायात् कृतधि समास इति प्रातिपदिक संज्ञायां सुविभक्तौ सौजस इत्यादिना सूत्रेण अनुबंध लोपे वाह भ्रश स इति जाते। हलंग्याभ्यो दीर्घात् सुतिस्य प्रक्तम हल इति सुलोपे वाह भ्रश इति जाते। तत्र एकं सूत्रमस्ति वृश्च अग्रे सूत्रमस्ति सुप्यजातौ णिनिस्ताच्छिल्ये सुप्यजातौ णिनिस्ताच्छिल्ये सुपी अजातौ णिनिः ताच्छिल्ये एवं चत्वारि पदानि सूत्रे सन्ति। तृतीयाध्यायस्य द्वितीयपादस्य 8सप्ततितमं सूत्रं विधिसूत्रं णिनि प्रत्यय विधानं करोति। अतः एतस्य अर्थे अस्ति अजात्यर्थे अजातौ अजाति अर्थे अर्थात जाति भिन्ने अर्थे सुपी धातुः णिनि भवति ताच्छिल्ये द्योत्ये तस्य स्वभावः इति अर्थः यदा द्योतितः भवति तर्हि णिनि प्रत्ययः भवति। उष्णभोजी उष्णं भोक्तुं शीलमस्य सः उष्णभोजी। उदाहरणमस्ति अस्य सह शीलम यस्य स तच्छीलः बहुव्रीहि समासे अस्ति। तच्छीलस्य भावः ताच्छिल्यं स प्रत्यय ताच्छिल्यं न जाति अजाति तस्याम अजातौ न तत्पुरुषः सुपी अजातौ णिनि ताच्छिल्येति सूत्रस्य छेदः अस्ति इति पूर्वम् अस्माभिः चर्चा कृता। सूत्रस्य अर्थः अस्ति अत्र अजात्यर्थे अर्थात जाति भिन्नार्थे सुबन्त धातोः सुबन्त उपपदे धातोः णिनि स्यात् णिनि प्रत्ययः स्यात् ताच्छिल्ये अर्थे द्योत्ये। णिनि प्रत्यय इन शेष भवति णकारः इकारौ च इत्संज्ञकौ। उदाहरणं साधयामः उष्णभोजी उष्णं भुङ्क्ते तच्छीलः यह उष्णं भोजनं करोति यस्य स्वभावः उष्णं भोक्तुम् अस्ति सः उष्णभोजी अस्ति। इत्यर्थे उष्णम् इत्युपपदात् भुज पालन अभ्यवहारयो धातोः अर्थद्वयमस्ति अस्य पालनं पुनः अभ्यवहार इति भुज धातोः सुप्यजातौ णिनिस्ताच्छिल्ये इति सूत्रेण णिनि प्रत्यय अनुबन्धलोपे उष्ण अम भुज इन कर्तृकर्मणो कृति इति कर्मणः षष्ठ्यां उष्ण ङस भुज इन उष्णमिति कर्म आसीत् अतः तस्य षष्ठी भविष्यति। उष्ण अम स्थाने षष्ठी ङस उष्ण अस भुज इन इति जाते। पुगंत लघुपदस्य च इति उपधायां यह उकारे अस्ति तस्य ओकारे गुणे उष्ण अस भोजिन इति जाते। उपपद मतिंग इति उपपद समासे समासत्वात् कृतदि समासाश्चेति प्रातिपदिक संज्ञा सुपो धातु प्रातिपदिकयो इति ङस इति सुप्रत्यय से लुकी उष्ण भोजिन इति शेषः भवति इति जाते। पुनः एकतेश विकृत न्यायात् कृतदि समासाश्चेति सूत्रेण प्रातिपदिक संज्ञायां सोजस मौट इत्यादिना सूत्रेण प्रथमायाः एकवचने सुप्रत्यये उष्ण भोजिन स इति जाते। इन्हन पुषार्यम नाम सौ इति सूत्र सहयोगेन शौच इति सूत्रेण उपधा दीर्घे तस्य इनन्तस्य उपधा अस्ति इकारः तस्य दीर्घे ईकारे उष्णभोजीन इति जाते। उष्णभोजीन स इति जाते।
हलंग्याभ्यो दीर्घासुतिस्य प्रक्तम हल इति सैलोपे हलंत पश्चात अस्ति सु नकारांतात परे नकारात् परे अस्ति अतः हलंग्याभ्यो द्वारा लोपे सैलोपे न लोपः प्रातिपदिकान्तस्येति न लोपे उष्णभोजी इति रूपं सिद्धं भवति। अस्तु वयम् अग्रे अग्रिम सूत्राणि स्वीकृत्य पुनः मिलामः। भवद्भ्यः सर्वेभ्यः नमो नमः।